बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते चतुर्थ स्कंधे अथ चतुर्विंशो अध्यायः। श्री मैत्रेय उवाच। विजिताशोधिराजासीत् पृथुपुत्रः पृथुश्रवाः यवीयोभ्यो ददात् काष्ठा भ्रातृभ्यो भ्रातृवत्सलः हर्यक्षायादिसत्प्राचीं धूम्रकेशाय दक्षिणां प्रतीचिम्ब्रकसंज्ञाय तुर्यां द्रविणसे विभुः अन्तर्धानगतिं सक्राल लब्ध्वान्तर्धान संगितः अपत्यत्रयमाधत्त शिखण्डिन्यां सुसम्मतम् पावकः पवमानश्च शुचिरित्यग्नयः पुरा वसिष्ठशापादुत्पन्नाः पुनर्योगगतिं गताः अन्तर्धानो नभस्वत्यां हविर्धानं विन्दत य इन्द्रमश्वहर्तारं विद्वानपि च जघ्निवान् राज्ञां वृत्तिं करादान दण्डशुल्कादिदारुणं मन्यमानो दीर्घशत्र व्याजेन विससर्जः तत्रापि हंसं पुरुषं परमात्मानमात्मदृक् यजस्तल्लोकतामाप कुशलेन समाधिना हविर्धानाद्धविर्धानि विदुराशूतषट्सुतान् बर्हिष्पदं गयं शुक्लं कृष्णं सत्यं जितव्रतम् बर्हिषत्सु महाभागो हाविर्धानिः प्रजापतिः क्रियाकाण्डेषु निष्णातो योगेषु चाकुरुद्वः यस्येदं देवयजनमनु यज्ञं वितन्वतः प्राचीनाग्रैः कुशैरासीत् आस्त्रितं वसुधातलं सामुद्रीं देवभोक्ताम् उपयेमे सतद्रुतिम् इयां वीक्ष्य चारु सर्वाङ्गीं किशोरीं सुष्ठुवलङ्कृतां परिक्रमन्तीमुद्बाहे चक्रमेऽग्निः सुखीमिव विबुधासुरगन्धर्व मुनिसिद्धनरोरगाः विजिताः सूर्यया दिक्षु क्वणयन्त्यैव नूपुरैः प्राचीनबर्हिषः पुत्रा सतद्रुत्यां दशाभवन् तुल्यनाम व्रताः सर्वे धर्मस्नाताः प्रचेतसः पित्रादिष्टाः प्रजासर्गे तपसेर्नवमाविशन् 10 वर्षसहस्राणि तपसार्चं स्तपस्पतिं यदुक्तं पथि दृष्टेन गिरिसेन प्रसीदता तद्ध्यायन्तो जपन्तश्च पूजयन्तश्च संयताः। श्री विदुर उवाच। प्रचेतसां गिरित्रेण यथासीत् पथि संगमः यदुताः हरः प्रीतस्तन्नो ब्रह्मन् वदार्थवत् संगमः खलु विप्रर्षे शिवेनेह शरीरिणां दुर्लभो मुनयो दध्युर् असंगाद्यं भीप्सितम् आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे शक्त्यायुक्तो विचरति घोरया भगवान् भवः। श्री मैत्रेय उवाच।
प्रचेतसः पितुर्वाक्यं शिरसादाय साधवः दिशं प्रतीचिं प्रयुस्तपस्याद्रतचेतसः समुद्रमुपविस्तीर्णम् अपश्यन् सुमहत्सरः महन्मन् इव स्वच्छं प्रसन्नसलिलाशयं नीलरक्तोत्पलाम्भोज कल्हारेन्दीवराकरं हंससारसचक्रावक कारण्डवनिकूजितं मत्तभ्रमरसौस्वर्यहृष्टरोमलताङ्घ्रिपं पद्मकोशरजो दिक्षु विक्षिपत्पवनोत्सवं तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरं विस्मयो राजपुत्रास्ते मृदङ्गपडवाद्यनु तर्हेव सरसस्तस्मान्निष्क्रामन्तं सहानुगम् उपगीयमानम् अमरप्रवरं विबुधानुगैः तप्तहेमनिकायाभं सितिकण्ठं त्रिलोचनं प्रसादसुमुखं वीक्ष्य प्रणेमुर्जातकौतुकाः सतान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः धर्मज्ञानशीलसम्पन्नान् प्रीतानुवाचः। श्रीरुद्र उवाच यूयं वेदि सदा पुत्रा विदितं वश्चिकीर्षितम् अनुग्रहाय भद्रं वा एवं मे दर्शनं कृतं यः परं रंहसः साक्षात् त्रिगुणाजीवसंगितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे स्वधर्मनिष्ठः शतजन्मभिः पुमान् विरञ्चितामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवं पदं यथाहं विबुधा कलात्यये अथ भागवता यूयं प्रियाः स्थ भगवान् यथा न मद्भागवतानां च प्रेयानन्योऽस्ति कर्हिचित् इदं विवेक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयस्करं चापि श्रूयतां तद्वदामि वः। श्री मैत्रेय उवाच इत्यनुक्रोश्य हृदयो भगवानाह तान् शिवः बद्धाजलीन् राजपुत्रान् नारायण परो वचः। श्री रुद्र उवाच जितं ता आत्मविदधुर्यस्वस्तये स्वस्तिरस्तु मे भवताराधसाराधं सर्वस्मा आत्मने नमः। नमः पंकजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे संकर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो निरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निवृत्तात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिसदे नमः। नमो हिरण्यवीर्याय च
चातुर्होत्राय तन्तवे नम ऊर्ज इसे त्रय्याः पतये यज्ञऋतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजो बलाय च अर्थलिंगाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुस्मै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्म विपाकाय मृतवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीढुसेऽहङ्कृतात्मने चेत आकुतिरूपाय नमो वाचो विभूतये दर्शनं नोद्दिद्रक्षूणां देहि भागवतार्चितम् रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्रावृतघनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं स्निग्धप्रावृतघनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसितपाङ्मलकैरूपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलं शङ्खचक्रगदापद्ममालामण्युत्तमर्धिमत् सिंहस्कन्धत्विशोभिभृत सौभगग्रीवकौस्तुभं श्रियान्पायन्याक्षिप्त निकषाश्मोरसोल्लसत् पूररेचकसंविघ्न वलिवल्गुदलोदरं प्रतिसङ्क्राम्य यद्विश्वं नाभ्यावर्त गभीरया श्यामश्रोण्यधीरोचिष्णु दुकूलस्वर्णमेखलं समचार्वाङ्घ्रिजङ्घोरु निम्नजानुदर्शनं पदासरत्पद्मपलाशरोचिषा नखद्युभिर्नोन्तरघं विधुन्वता प्रदर्शय स्वयं पास्तसाध्वशं पदं गुरुमार्गगुरुस्तमोजुषाम् एतद्रूपमनुध्येयम् आत्मशुद्धिमभीप्सिताम् यद्भक्तियोगो अभेदः स्वधर्मम् अनुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तं दुराराध्यमाराध्ये सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत्
पादमूलं विना बहिः यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्ये शौर्यविस्फुजितभ्रुवा क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवं भगवत्सङ्गसङ्गस्य मर्त्यानां किमुताशिषः अथानघाङ्घ्रिघेस्तौ कीर्तितीर्थयोरन्तर्वहि स्नानविधूतपाप्मनां भूतेषु अनुक्रोशसु सत्त्वशीलिनां स्यात् संगमोऽनुग्रह एष नस्तौ। इसको फिर से पढ़ते हैं। अथानघाङ्घ्रेस्तौ कीर्तितीर्थयोरन्तर्वहि स्नान विधूतपाप्मनां भूतेषु अनुक्रोश सुसत्त्वशीलिनां स्यात् संगमो अनुग्रह एष नस्तौ। न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिम्। यत्रेदं व्यजते विश्वं विश्वस्मिन्नौ विभाति यत् यत्रेदं व्यज्यते विश्वं विश्वमिन्वभाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतम्। यो मायेदं पुररूपया सृजद् बिभर्ति भूयः क्षपत्य विक्रियः यद्भेदबुद्धिः सदिवात्मधुस्थया तमात्मतन्त्रं भगवन् प्रतिमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च त एव कोविदाः। त्वमेक आद्यः पुरुषः सुप्तशक्तिस्तया रजः सत्त्वतमो विविध्यते महानहं खं मरुदग्निवार्धराः सुरर्षयो भूतगणा इदं यतः सृष्टं स्वशक्त्येदम् अनुप्रविष्टः चतुर्विधं पुरमात्मांशकेन अथो विदुस्तं पुरुषं सन्तमतः भुङ्क्ते ह्रसिकैर्मधुसारघं यः स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः भूतानि भूतैरनुमेय तत्त्वो भूतानि भूतैरनुमेय तत्त्वो घनाबलिर्वायुरिवा विश्वह्यः प्रमत्तमुच्चैरतिकृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वं प्रमत्तः सहसाभिपद्यसे छुल्लेलिहानो हिरिवाखुमन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेव मानव्ययमानकेतनः विशङ्कयास्मद्गुरुरर्चति स्म तद् विनोपपत्तिं मनवश्चतुर्दश। अथ त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयध्वस्तं कुतश्चिद्भया गतिः इदं जपत भद्रं वो विशुद्धा नृपनन्दनाः स्वधर्म अनुतिष्ठन्तो भगवत् अर्पिताशयाः तमेवात्मानमात्मस्थं
सर्वभूतेष्वस्थितं पूज्यध्वं गृह्णन्तश्च ध्यायन्तश्चाशकृद्धरिं योगादेशमुपासाद्य धारयन्तो मुनिव्रताः समिहितधियः सर्व एतदभ्यसतादृताः इदमाह पुरास्माकं भगवान् विश्वसृक्पतिः भृगवादीनाम् आत्मजानां शिश्रक्षुः संशिशक्षतां ते वयं नोदिताः सर्वे प्रजाः सर्गे प्रजेश्वराः अनेन ध्वस्ततमसः शिशक्ष्मो विविधाः प्रजाः अथेदं नित्यदायुक्तो जपन्न वहितः पुमान् अचिराच्छ्रेय आप्नोति वासुदेवपरायणः श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननौर्व्यसनार्णवम् य इमं श्रद्धया युक्तो मद्गीतं भगवतीस्तवम् अधियानो दुराराध्यं हरिमाराधयत्यसौ विन्दते पुरुषो मुष्माद्यदिच्छत्य सत्वरं मद्गीतात्सु प्रीताश्रेय सामेकवल्लभात् इदं यः कल्य उत्थाय प्राञ्जलिः श्रद्धयान्वितः शृणुयात् श्रावयेन्मर्त्यो मुच्यते कर्मबन्धनैः गीतं मयेदं नरदेवनन्दनाः परस्य पुंसः परमात्मनः स्तवं जपन्ते एकाग्रधियस्तपोमहच्चरध्वमन्ते तत् आप्स्यथेप्सितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे रुद्रगीतं नाम 24वाध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पितम्। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। अपने गुरु माता पिता की जय। संत समाज की जय। जय जय श्री सीताराम। जय जय श्री राधे। हर हर महादेव।